सत्कर्ता सकृता साधुजननारायणो नरः असङ्ख्य विशिष्ट विशकृतिभिः सिद्ध्यर्थ सिद्धि सङ्कल्प सिद्धि सिद्धि साधनम्। वृषाय वृषो वृष पर्व वृषोदर धनु धन विविक्त सुधिसागरम् शुभजो दुर्व महेन्द्र महेन्द्र वस्तु वस्तु नैकर्व वृष ऋष शिविवित प्रकाशन अजो अजस्ते जो दुतिधर प्रकाश प्रतापन श्रद्धास्ताक्षरो मन्त्र शङ्करादति आमृता सद्भुवो भानु शशि सिन्धु सुरेश्वर औषध जगत सेतु सत्य धर्म पराक्रम भूत वनो नो पवनो पवनो नल नल भो काम काम कृतान्त काम काम मृदा प्रभु युगादि कृत भक्तो नैकमायो मासन आदिशो व्यक्तरूप सजिनन्दिता इष्ट विशिष्टे शिष्टे शिखण्डी नौसो वृष कोधा कोदकितार्थाम विशो बाहु मयिधर अच्युतो प्रतिपा पाणायं पाणायो बाणवान सुतां वामनासो अच्युतो वृद्धा पाणं पाणादो वासवानुजम् अपामनिधिराधिष्ठन संवित प्रतिष्ठिताम् स्कन्दरो कन्द दुर्गो दुर्गो वरदो वायुवाहन वासुदेव विवाहिदेव पुरन्दर अशोका तार तर सुरेश जनेश्वर अनुकूल तथावत परिपरिवेषणां पनाभवादिक्षे पद्मगर्भशरीरे मये महर्षित्रिद्वो विभागमा माचो गरुडो अतुलो सरभो भीम समरयो हरि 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 सर्वलक्षण लक्षण लक्ष्मी वनस्पतिञ्जय विचरो रोहित मार्गो हेतु दामोदर सह महीधर महाभागो वेगवानमितासन उद्भवो भोषणं देव श्रीकर परमेश्वरं कणं कणकर्ता विकर्ता गणो गुह व्यवस्था व्यवस्थानो संस्थानो संस्थानो ध्रुवाम् परिदं परमावस्थुष्टपुष्टसुवेषणां मन रामो विरामो विरजो मार्गो नयो नये नये वीरशक्तिमतां श्रेष्ठो धर्मो धर्म तु मां वैकुण्ठो पुरुष पाण पाणाय पणं पृथु हिरण्यगर्भो सदृग्धो व्यास वायुर्मौदतं ऋतुसूदन काल परमेति परिग्राम उग्रसम्मा सर्वदक्ष विश्राम विश्वदक्षिणाम। सक्नु कति आदि पढा छोड्दा नि हुन्छ कि एकादै भयो? ओम नमो।